ॐ श्री संकटनाशन गणेश स्तोत्रम्। ॐ प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासं स्मरेन्नित्यमायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षम् गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रम् धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद्गणपतिस्तोत्रम् षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिम् च लभते नात्र संशयः। अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ श्रीनारदपुराणे सङ्कटनाशनम् नाम गणेशस्तोत्रम् सम्पूर्णम्।